इदं सुरूपं तथा वा कलत्रं यशश्चारुचित्र धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम्। श्री गुरुभ्यो नमः। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या स्युक्तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। प्रथमाध्यायस्य तृतीये पादे पञ्चमम् अधिकरणम्। तत्र अस्मिन् अधिकरणे भाष्यकारमतरीत्या एकम् अधिकरणं रचितम्। अत्रैव वार्तिकरीत्यापि अन्यप्रकारेण अस्य अधिकरणस्य रचना कृता वर्तते। तत्र आदौ भाष्यकारमतेन पञ्चमम् अधिकरणं निरूप्यते। यवादिशब्दाः किं द्व्यर्थाः नो वार्यं म्लेच्छ साम्यतः दीर्घशूक प्रियङ्ग्वाद्याः द्वयेऽप्यर्था विकल्पिताः यत्राण्या इति शास्त्रस्था प्रसिद्धिस्तु बलीयसी शास्त्रीयधर्मे तेनात्र प्रियङ्ग्वादि न गृह्यते। पूर्वस्मिन् अधिकरणे आचारस्य अर्थात शिष्टाचारस्य प्रामाण्यं निरूपितम्। तत् कस्मिन् विषये इत्युक्ते अनुष्ठेय पदार्थ विषये प्रामाण्यं निरूपितम्। अधुना शब्दः तदर्थः तयोः सम्बन्धग्रहे अस्य शब्दस्य अयम् अर्थः इति निरूपणवेलायां ये शिष्टाः त्रैवर्णिकाः वर्तन्ते तेषां यस्मिन् अर्थे शब्दस्य व्यवहारः स एव अर्थः ग्राह्यः उत तदितराणामपि यः व्यवहारः कस्मिंश्चित् अर्थे सोऽपि अर्थः शब्दस्य अर्थः इति ग्राह्यो न वा इति विचारः क्रियते। प्रासंगिकी संगतिः वर्तते। पूर्वस्मिन् अधिकरणे तु अनुष्ठान विषये शिष्टाचारस्य प्रामाण्यं निरूपितम्। अधुना तु तत्र न विचारः क्रियते। शब्द तदर्थ विषये विचारः तत्रापि आर्याणाम् एवं तदितराणां च प्रसिद्धिः क्व वर्तते, तत्र कः प्रकारः ग्राह्यः इति प्रसङ्गात् निरूप्यते। यवमयश्चरुर्भवति वाराही उपानहौ उपमुञ्चते इति श्रूयते। अस्मिन् अधिकरणे इदं वाक्यं द्वयं विषयः भवति। संशयः कः? तत्र अस्मिन् वाक्ये इत्युक्ते यवमयश्चरुर्भवति इत्यत्र यवशब्दः अत्र संशयविषयः वर्तते। एवं वाराही उपानहौ उपमुञ्चते इत्यत्र वराह शब्दः, तयोः शब्दयोः कः अर्थः इति विचारः क्रियते। तत्र यवशब्दं प्रयुञ्जते इत्यत्र अन्वयः। पश्यन्तु, यवशब्दम् आर्याः दीर्घशूकेषु प्रयुञ्जते। आर्याः एतादृश यवशब्दस्य कस्मिन् अर्थे व्यवहारं कुर्वन्ति इत्युक्ते यवशब्दं दीर्घशूकेषु इत्युक्ते तत्र तीक्ष्णशिखा। पश्यन्तु, यवाः अस्माभिः उपयुज्यन्ते किल, ते कीदृशाः भवन्ति इत्युक्ते बास्मती रैस् इति अस्माभिः उच्यते किल, तद्वत् भवन्ति। दीर्घाः भवन्ति, तेषाम् उपरि भागः तीक्ष्णः दीर्घश्च भवति।
अयं पदार्थः दृष्टः वा भवता? दृष्टः दृष्टः एतादृशमेव किल भवति। तदेव दीर्घशूकशब्देन उच्यते। दीर्घशिखावन्तः धान्याः इत्यर्थः। एतादृशपदार्थे येनं शब्दं प्रयुञ्जते के आर्याः तदेव वदति। तत्र यवशब्दम् आर्याः दीर्घशूकेषु प्रयुञ्जते। एवमेव वराहशब्दं च सूकरे प्रयुञ्जन्ते आर्याः। भवतु एतदेव पदम् अन्यैः अन्यस्मिन् अर्थे उपयुज्यते। तस्मिन् अर्थे पश्यन्तु। म्लेच्छास्तु यवशब्दं प्रियङ्गुषु, प्रियङ्गुः इत्यपि कश्चन धान्यविशेषः एव। सप्तग्राम्याः सप्तारण्याः इति विभागः क्रियते किल, तत्र सप्तग्राम्याः इत्यत्र ग्राम्यधान्यत्वेन अयं निर्दिष्टः वर्तते। अयम् अन्यः धान्यः यवापेक्षया भिन्नः भवति। तदेव वदति म्लेच्छास्तु यवशब्दं प्रियङ्गुषु वराहशब्दं च कृष्णशकुनौ। कृष्णशकुनौ इत्युक्ते काके इत्यर्थः। कृष्णशकुनिः इति शब्दस्य काकः इत्यर्थः। तर्हि पश्यन्तु अत्र शब्दः समानः, परन्तु कस्मिन् अर्थे व्यवहारः इति चेत् तत्र विप्रतिपत्तिः वर्तते। केषाञ्चित् अन्यस्मिन् अर्थे, अन्येषां तु अन्यस्मिन् अर्थे इति स्थितिः वर्तते। अधुना कः व्यवहारः ग्राह्यः अस्माभिः इति प्रश्नः वर्तते। अयमेव संशयः अस्मिन् अधिकरणे। संशयः सम्यक् गृहीतः किल। तथा सति एवं सति लोकव्यवहारेण निश्चेतव्येषु शब्दार्थेषु आर्यं म्लेच्छ प्रसिद्धयोः समानबलत्वात् उभयविधाः अपि अर्थाः विकल्पेन स्वीकार्याः इति पूर्वपक्षे प्राप्ते। पश्यन्तु अत्र लोकव्यवहारः एव प्रमाणं भवति। आर्याणां यवे व्यवहारः भवति चेत् तथैव अन्येषाम् अन्यत्र व्यवहारः वर्तते। तर्हि व्यवहारः तुल्यः उभयत्र। उभयत्र इत्युक्ते उभयोः अर्थयोः तुल्यः वर्तते। अतः विकल्पेन अर्थद्वयमपि ग्राह्यम् इति पूर्वपक्षी कथयति। तथा सति लोकव्यवहारेण निश्चेतव्येषु अर्थेषु शब्दार्थेषु आर्यं म्लेच्छ प्रसिद्धयोः समानबलत्वात्। कुतः लोके व्यवहारः उभयोः वर्तते एव। तत्र अस्माभिः प्राबल्य दौर्बल्य विचारः न कर्तुं शक्यः वर्तते। अतः समानबलत्वात् उभयविधाः अपि अर्थाः। किमर्थम् एवं वदति समानबलत्वात् लोकव्यवहारे इति? यदि वेदे विद्यमानस्य कस्यचित् शब्दस्य अर्थः निरूपणीयः चेत् तदानीम् आर्यप्रसिद्धिमादाय अस्माभिः वक्तुं शक्यते। तस्यैव प्राबल्यं वर्तते। कुतः? तेषामेव तत्र अधिकारः वर्तते। ते एव तत्र शब्दार्थं सम्यक् बुद्ध्वा अनुष्ठाने मन्त्रान् उच्चारयन्ति। अतः तेषामेव तत्र अधिकव्यवहारः दृश्यते। अतः वैदिकशब्दविषये तु तेषामेव व्यवहारः, तेषामेव आर्याणां व्यवहारः प्रमाणं भवितुमर्हति। अधुना तु तत्र विचारः नास्ति। वेदे विद्यमानशब्दस्य अर्थनिर्णयः लोकव्यवहारमादाय किल उच्यते। अधुना लोकव्यवहारे तु उभयोः समबलता अस्ति। अतः अस्यैव व्यवहारः योग्यः, अस्य न योग्यः इति वक्तुं न शक्यते इति अभिप्रायः। अत एव पश्यन्तु, लोकव्यवहारेण निश्चेतव्येषु इति विशेषणं दत्तं। न केवलं निश्चेतव्येषु अर्थेषु इत्युक्तं, लोकव्यवहारमादाय यत्र निर्णयः क्रियते तादृशस्थलेषु समानबलत्वात् उभयविधाः अपि अर्थाः विकल्पेन स्वीकार्याः इति प्राप्ते सिद्धान्तः उच्यते।
शास्त्रीय धर्मावबोधे शास्त्र प्रसिद्धि बलीयसी प्रत्यासन्नत्वात् अविच्छिन्न पारंपर्यगतत्वाच्च। पश्यन्तु, यद्यपि लोकव्यवहारेण अयं निर्णयः कर्तव्यः इति स्थितिः वर्तते, अथापि कुत्र विद्यमान शब्दस्य विषये विचारः क्रियते इत्युक्ते वेदे विद्यमान शब्दस्य विचारः क्रियते, कस्मिन् अर्थे अयं शब्दः प्रयोक्तव्यः इति। तर्हि तैः वेद अध्येतृभिः यस्मिन् अर्थे प्रयोगः क्रियते स एव प्रयोगः स्वीकर्तव्यः वर्तते इति उच्यते। शास्त्रीय धर्म अवबोधे अवगमने कस्य प्रसिद्धिः बलीयसी इत्युक्ते आर्याणामेव। कुतः? तेषामेव तत्र अधिकारः वर्तते। शास्त्र प्रसिद्धिः बलीयसी प्रत्यासन्नत्वात्। कुतः तथा इत्युक्ते शास्त्र प्रसिद्धिः इत्युक्ते शास्त्र विषयकं यद्गमकं प्रमाणं तस्यैव तत्र बलवत्वं वर्तते। कुतः? प्रत्यासन्नत्वात्। तेषामेव तत्र नैकट्यं वर्तते। वेद पदार्थ विषये, वेद पदानाम् अर्थ निर्णय विषये तेषामेव नैकट्यं, सन्निधिः अधिकः वर्तते। प्रत्यासन्नत्वात् किञ्च अविच्छिन्न पारंपर्य आगतत्वाच्च। ये वेदम् अधीत्य कर्म कुर्वन्ति ते अविच्छिन्न परंपरया एतादृश अनुष्ठानं कुर्वन्तः वर्तन्ते। तत्रापि कस्मिन् अर्थे यवशब्दस्य प्रयोगं कुर्वन्ति इत्युक्ते एतादृश दीर्घशूक विषये एव, न तु प्रियं विषये। एवमेव वराह शब्दस्य सूकरे एव उपयोगं कुर्वन्ति। तर्हि अविच्छिन्न परंपरया एतैः तादृश प्रयोगः क्रियते इति कृत्वा तदेव अत्र प्रमाणं भवति। शास्त्रे किञ्च अत्र एकं विनिगमकं प्रदर्श्यते। विनिगमकम् इत्युक्ते पक्षद्वयम् उपस्थापितं वर्तते, तेषु इदमेव स्वीकर्तव्यम् इत्यत्र किञ्चित् कारणं प्रदर्शितं चेत् तदेव विनिगमकम् इत्युच्यते। अन्यतर पक्ष साधक युक्तिः तत् किमस्ति पश्यन्तु। शास्त्रे यवविध्यर्थवादे एवं श्रूयते। यवमयश्चरुर्भवति इत्यत्र यवाः विधीयन्ते। तत्र अर्थवादवाक्यम् एवमस्ति, यत्र अन्याः ओषधयः मलायन्ते अथ एते मोदमानाः इव उत्तिष्ठन्ति इति वर्तते। कः अर्थः अस्य वाक्यस्य? यत्र इत्युक्ते यस्मिन् काले अन्याः ओषधयः म्लायन्ते इत्युक्ते सस्याः यदा यस्मिन् काले स्वीयं फलं दत्वा फलानि भवन्ति, फलानि इत्युक्ते निस्साराः भवन्ति इत्यर्थः। तथा यस्मिन् काले भवन्ति तस्मिन्नेव काले एतेषां यवानाम् उत्पत्तिः मोदमानाः तिष्ठन्ति इत्यस्य अभिप्रायः सधान्यं तिष्ठन्ति इत्यर्थः। तर्हि सः कालः कस्य भवति इत्युक्ते यवानामेव वर्तते। कुतः? प्रियङ्गुः तु धान्यानाम् अन्यधान्यानाम् उत्पत्तेः प्रागेव उत्पाद्य नष्टाः निस्साराः भवन्ति। तत्र ऋतवः भवन्ति किल। एवं चिन्तयन्तु, एवं किञ्चित् बुद्धौ संस्थाप्य शिशिर ऋतौ अन्याः ओषधयः उत्पद्यन्ते इति चिन्तयन्तु। ततः प्रागेव प्रियङ्गु धान्यम् उत्पत्तिं प्राप्य अनन्तरं नष्टाः इत्युक्ते शुष्काः भवन्ति। परन्तु यवाः तथा न भवन्ति। यत्र शिशिर ऋतौ अन्य धान्यानि उत्पद्यन्ते ततः परं वसंत ऋतु इति चिन्तयन्तु, तदानीम् उत्पद्यन्ते इति स्थितिः वर्तते। तर्हि अर्थवादवाक्यवशात्
एतादृश अर्थः अवगम्यते किल यत्र अन्याः ओषधयः म्लायन्ते तथा अत एते मोदमानाः तिष्ठन्ति इति एतादृश अर्थवर्णनं कस्मिन् धान्ये संगच्छते यव यवशब्दस्य दीर्घशूकस्वीकारे अर्थवादोक्त अर्थसम्पत्तिः भवति उपपत्तिर्भवति अथवा प्रियङ्गुस्वीकारे कुत्र भवति उपपत्तिः यवे यव भवति तदेव अत्र निरूप्यते यत्रान्या ओषधयो म्लायन्ते अथ एते मोदमानाः तिष्ठन्ति इति इतर औषधि विनाशकाले अभिवृद्धिः दीर्घशूकेषु दृश्यते न तु प्रियङ्गुषु तेषां इत्युक्ते प्रियङ्गूणाम् इतर औषधि परिपाकात् पूर्वं पच्यमानत्वात् उत्पत्तेः लोकप्रसिद्धत्वात् इत्यर्थः। एकः शब्दः अधुना निरूपितः कस्मिन् अर्थे अयं शब्दः उपयोक्तव्यः इति। ततः परं वाराहः उपानत् इति वर्तते। वाराहोपानत् विध्यर्थवादश्च एवं भवति इत्युक्ते वाराहि उपानः उपमुञ्चते इत्यत्र विद्यमान अर्थवादवाक्यम् एवमस्ति। वराहं गावः अनुधावन्ति इति। गावः अनुधावन्ति तत्पश्चात् धावन्ति इत्यर्थः। इति गवाम् अनुधावनं सूकरे एव सम्भवति न तु कृष्णशकुनौ काके न सम्भवति। कुतः काकः डयते न धावति। तस्य पृष्ठतः यदि काकः अपि धावनं कर्तुं समर्थः तर्हि तम् अनुधावति वराहः इति वक्तुं शक्यते। अथवा वराहस्य वा कदाचित् डयनयोग्यता भवेत् तर्हि एतादृशवर्णनं कर्तुं शक्यते। तथा नास्ति। अतः किम् अवगम्यते वराहशब्दस्य सूकरः इत्येव अर्थः। कस्मात् अवगम्यते गावः अनुधावन्ति इति यस्मादस्ति तस्मात् वराहशब्दस्य सूकरः इत्येव अर्थः इति निर्णयः क्रियते। गवाम् अनुधावनं सूकरे सम्भवति न तु कृष्णशकुनौ तस्मात् दीर्घशूकादिः यवादिशब्दार्थः इति भाष्यकारमतानुसारेण इदम् अधिकरणं रचितं वर्तते। श्लोकस्य अर्थं वदामि। यवादिशब्दाः किं द्व्यर्थाः अर्थद्वयेपि शक्ताः किम् इत्युक्ते एकस्यैव शब्दस्य वाच्यार्थौ द्वौ वर्तेते इति वा द्व्यर्थः नो वा व्यर्थः न वा अथवा इत्युक्ते एकः एव अर्थः वा किम् आदाय एवं रूपेण प्रश्नः इत्युक्ते आर्यं लेच्छ साम्यतः साम्यात् उभयोः साम्यमस्ति लोकव्यवहारे इति कृत्वा द्व्यर्था वा इति प्रश्नः संशयः। दीर्घशूकप्रियङ्गवाद्याः द्वयेऽपि अर्थाः विकल्पिताः आर्यं लेच्छ साम्यतः उभयत्रापि व्यवहारः अस्तु एकस्यैव शब्दस्य अर्थद्वयमस्तु इति पूर्वपक्षी कथयति। कुतः आर्यं लेच्छ साम्यतः द्वयेऽपि अर्थाः विकल्पिताः इति पूर्वपक्षः। अधुना सिद्धान्तः यत्र अन्याः यत्रान्या इति वेदवाक्यं किञ्चिदस्ति किल अर्थवादवाक्यं तदादाय इति शास्त्रस्था प्रसिद्धिः तु बलीयसी तदेव अत्र बलवदस्ति प्रमाणम् इति कृत्वा तादृशप्रसिद्धि शास्त्रप्रसिद्धिमादाय निर्णयः क्रियते। शास्त्रीयधर्मे प्रसिद्धिस्तु शास्त्रप्रसिद्धिस्तु बलीयसी इत्यर्थः। शास्त्रीयधर्मे पश्यन्तु यत्र अन्वयः कुत्र इति पश्यन्तु यत्र अन्याः इति शास्त्रस्था प्रसिद्धिः शास्त्रीयधर्मे बलीयसी तेन तस्मात् अत्र अस्मिन् वाक्ये प्रियङ्गवादि न गृह्यते किन्तु यवशब्दस्य दीर्घशूकः इत्येव अर्थः इति भाष्यकारमतानुसारेण अधिकरणं रचितम्। वार्तिककाराः
अन्यप्रकारेण अत्रैव अधिकरणं रचयन्ति। अत्र वार्तिककारः पीडुशब्दम् उदाजहार तञ्च म्लेच्छाः हस्तिनि प्रयुञ्जते आर्यास्तु वृक्षे। किमर्थं वार्तिककाराः अत्र अधिकरणान्तरं विषयान्तरं स्वीकृत्य रचयन्ति इत्युक्ते किञ्चित् स्वारस्यं वर्तते। पश्यन्तु, अत्र पूर्वं यः विचारः कृतः तत्र आर्यप्रसिद्धिः ग्राह्या उत म्लेच्छ प्रसिद्धिः इति प्रश्नः। आर्यप्रसिद्धिरेव ग्राह्या इति निर्णयः कृतः। परन्तु तत्र निर्णयः केन प्रमाणेन केन प्रकारेण कृतः इति चेत् पश्यन्तु, तत्र वाक्यशेषमादाय शास्त्रं प्रमाणं किञ्चिदादाय निर्णयः कृतः, न तु केवल लौकिकव्यवहारमादाय। इत्युक्ते अधुना वयं पृच्छामः, एतावता वार्तिकरीत्या अधिकरणं न पठितम् अस्माभिः इति चिन्तयन्तु, केवलं भाष्यकारमतं पठितम्। तदानीं कश्चन प्रश्नः एवं पृष्टः अस्ति, वाक्यशेषः यत्र नास्ति तादृशस्थले, अधुना अहं पृच्छामि, पश्यन्तु, पीडुशब्दस्य कुत्र प्रसिद्धिः इति विचारं कुर्मः चेत् आर्यप्रसिद्धिः वृक्षे, वृक्षस्य नाम वर्तते। म्लेच्छप्रसिद्धिस्तु कुत्र वर्तते इत्युक्ते म्लेच्छाः हस्ति गजं वदन्ति। अधुना उभयोर्मध्ये कीदृशी प्रसिद्धिः, का प्रसिद्धिः ग्राह्या, कुत्र अर्थः ग्राह्यः इति प्रश्नः। किं वक्तुं शक्यते? केवलम् अस्माभिः भाष्यकारमतमेव पठितमस्ति। भाष्यकारमतं वृक्षेदं नास्ति। कुतः? तैः पूर्वस्मिन् अधिकरणे प्रसिद्धिरेव ग्राह्या इति साक्षात् नोक्तम्। अर्थवादवाक्यं प्रदर्श्य विनिगमकं किञ्चित् अस्ति इति प्रदर्शितम्। प्राबल्यम् आर्यप्रसिद्धित्वेन न निर्णीतं तैः। अवगम्यते वा? अवगम्यते। तत्र एकं निर्णायकं वाक्यं किञ्चित् प्रदर्श्य इदं वाक्यमस्ति शास्त्र प्रसिद्धिबोधकम् इति प्रदर्शितम्। तर्हि यत्र शास्त्रप्रसिद्धिः किञ्चित् नास्ति तादृशस्थले का गतिः? कथं निर्णयः कर्तुं शक्यते? इत्येव किल भवति, समबलतमे किल भवति। अधुना स्पष्टम् अवगतं? तदर्थमेव वार्तिककाराः वदन्ति तथा नास्ति, आर्यप्रसिद्धिरेव ग्राह्या। कुतः? शब्द तदर्थ विषये म्लेच्छापेक्षया आर्याणामेव आदरः अधिकः वर्तते, तैरेव तत्सर्वं सम्यक् परिपाल्यते इति कृत्वा सा एव प्रसिद्धिः ग्राह्या। तर्हि कीदृशम् उदाहरणं स्वीकर्तव्यमस्ति? यत्र निर्णायकम् अन्यत् किमपि नास्ति, वाक्यशेषः वा अर्थवादः, अर्थवादरूपेण वाक्यशेषः वा कोऽपि निर्णायकः कोऽपि नास्ति चेत् तादृशम् उदाहरणं स्वीकर्तव्यमस्ति। अवगतं वा? अधुना अवगतम्। तादृशम् उदाहरणं स्वीकरोति यत्र वाक्यशेषादि प्रमाणान्तरं नास्ति निर्णायकरूपेण। तर्हि तादृशस्थले कथं निर्णयः? आर्यप्रसिद्धित्वेनैव निर्णयः, न तु वाक्यान्तरमादाय। अतः तादृशम् उदाहरणं स्वीकृत्य अधिकरणं रचयति वार्तिककारः। अत्र वार्तिककारः पीडुशब्दम् उदाजहार उदाहरणरूपेण दत्तवान् अस्ति इत्यर्थः। तञ्च शब्दं म्लेच्छाः हस्तिनि प्रयुञ्जते गजे आर्यास्तु वृक्षे। अधुना कथं निर्णयः? अत्र तु वाक्यशेषः कोऽपि नास्ति चेत् तत्र अविप्लुत व्यवहारस्य, अविप्लुत इत्युक्ते अविच्छिन्न इत्यर्थः, अथवा अन्यत्र शब्द व्यवहारः इत्युक्ते एकः एव शब्दः, तस्य बहुषु अर्थेषु शक्तिं विहायापि प्रयोगः न क्रियते आर्यैः, अन्यैस्तु क्रियते। तथा शब्द तदर्थ संबंध ग्रहणे परिपालने वा अन्य त्रैवर्णिकेतराणाम् आर्येतराणां
आग्रहः नास्ति इत्यभिप्रायः। तत्र अविप्लुतव्यवहारस्य आर्येषु सम्भवात् वृक्षः एव पीलुशब्दार्थः। अत्र तु पश्यन्तु, शब्दार्थनिर्णयः केन प्रमाणेन कृतः? वार्तिकमतानुसारेण आर्यमतानुसारम् आर्यप्रसिद्धिम् अनुसृत्य। तर्हि आर्यप्रसिद्धिः एव तत्र निर्णायकं भवति अर्थनिर्णये। इदमेव वार्तिकारमते उक्तम्। अत्रैव प्राभाकरमतानुसारेण अधिकरणं निरूपयति। यवाद्यर्थार्निर्णयेन यद्वाक्यं न प्रमेति चेत् तद्वाक्यम् इति भवेत्। तद्वाक्यं न प्रमेति चेत् न शास्त्रस्य बलित्वेन तत्प्रसिद्ध्यार्थनिर्णयात्। स्पष्टोऽर्थः। कः अर्थः? पश्यन्तु, यवादि अर्थ अनिर्णयेन। तेषां मते अस्माभिः दृष्टमस्ति, सर्वथा किं वदन्ति, अर्थः एव न बुध्यते चेत् तद्वाक्यमेव अप्रमाणम्, अतः वेदस्य अप्रामाण्यम् इति कथयन्तः सन्ति। अस्माभिः प्रत्यधिकरणम् एवमेव दृश्यते। अत्रापि तथैव वर्णयति। यवमयश्चतुर्भवति इत्यस्मिन् वाक्ये यवशब्दस्य कः अर्थः इति निर्णयः एव कर्तुं न शक्यते। अतः अनिर्णायकत्वेनैव इदं वाक्यं वेदवाक्यम् अप्रमाणम् इति कथयति। यवादि अर्थ अनिर्णयेन तद्वाक्यं न प्रमा, तद्वाक्यं वेदवाक्यम् अप्रमाणम् इति चेत् न, तथा नास्ति, प्रामाण्यं वर्तते। कुतः? शास्त्रबलित्वेन, शास्त्रप्रसिद्धित्वेन, तत्प्रसिद्ध्या, शास्त्रप्रसिद्ध्या अर्थनिर्णयात्। उभयोर्मध्ये शास्त्रप्रसिद्धेः, लौकिकप्रसिद्ध्यपेक्षया शास्त्रप्रसिद्धेः बलीयत्वात् तदेव अत्र अर्थनिर्णायकं भवति इति स्पष्टः अर्थः। अत्रैव वर्णकान्तरम् इत्युक्ते अस्मिन् अधिकरणे यानि सूत्राणि वर्तन्ते तेषां योजनं द्विधा त्रिधा वा क्रियते। इत्युक्ते पश्यन्तु, यवमयश्चतुर्भवति इत्यत्र विचारः कृतः किल, तत्रापि तानि सूत्राणि योजयितुं शक्यन्ते। एवम् अन्यः कश्चन विचारः इतः परं करिष्यते, तत्रापि तानि सूत्राणि योजयितुं शक्यन्ते। सूत्रं तथैव भवति, तत्र परिवर्तनं न भवति, परन्तु सूत्रयोजनं तु प्रकारान्तरेण अन्यस्मिन्नपि अर्थे क्रियते चेत् तत्र वर्णकान्तरम् इति कथ्यते। वस्तुगत्या अत्र अधिकरणं द्वयं यथा भवेत् तथैव निर्णयः भवति। प्रथमवर्णके अन्यः कश्चन विषयः निर्णीतः भवति, द्वितीयवर्णके तु अन्यः कश्चन विषयः एव भवति। उभयोः सम्बन्धः कोऽपि अवश्यं भवेदिति आग्रहो नास्ति, भिन्नविषयः एव भवति। अत एव वर्णकान्तरम् इत्युच्यते। अयं शब्दः अस्माभिः तत्र योजनीयः वर्तते, वर्णकान्तरम् इति भवति। अन्यः एव कश्चन विषयः इत्युक्ते पश्यन्तु, अत्र कः विचारः? अस्मिन् तृतीयपादे प्रथमे अधिकरणे स्मृतेः प्रामाण्यं निरूपितम्। अनन्तरं स्मृतेः यत्र श्रुतिविरोधः भवति तत्र स्मृतेः अप्रामाण्यमपि निरूपितम्। अनन्तरं शिष्टाचारस्य प्रामाण्यं चतुर्थे अधिकरणे निरूपितम्। परन्तु ततः परं शिष्टाचारस्य श्रुतिविरोधे वा स्मृतिविरोधे वा अप्रामाण्यं न कथितम्। अस्माभिः आरम्भात् पठ्यते किल, तत्र कश्चन क्रमः दृश्यते। कथमिति पश्यन्तु, द्वितीयपादे प्रथमाधिकरणे अर्थवादानां प्रामाण्यम् उक्तम्। अनन्तरं तेषामेव अर्थवादानां साक्षात् विधायकत्वेन अप्रामाण्यम् उक्तम्। केवलं स्थावकत्वेनैव इति किञ्चित् उक्तम्।
अनन्तरं तृतीये पादे स्मृतेः प्रामाण्यमुक्तं तस्याः स्मृतेः कुत्र अप्रामाण्यं तदपि निरूपितम्। एवं चेत् चतुर्थे अधिकरणे शिष्टाकोपाधिकरणे आचारस्य शिष्टाचारस्य प्रामाण्यं निरूपितं चेत् यत्र विरोधः भवति इत्युक्ते स्मृतिविरोधः वा श्रुतिविरोधः वा भवति तत्र शिष्टाचारस्य अप्रामाण्यं निरूपणीयम्। तथैव किल क्रमः एतावत्पर्यन्तम् आदृतः, तर्हि अत्रापि स एव क्रमः आदरणीयः अस्ति, परन्तु मध्ये प्रसङ्गात् यववराहाधिकरणं यवमहेश्वरद्भवति इत्यत्र विचारः प्रवृत्तः। अतः मध्ये किं क्रियते, पूर्वस्मिन् चतुर्थे अधिकरणे शिष्टाचारस्य यत् प्रामाण्यं निरूपितं तस्य शिष्टाचारस्य अप्रामाण्यम् अधुना अत्र आपवादिक रूपेण आपवादिकी संगतिः वर्तते, तद् अपवादरूपेण अत्र निरूप्यते। तर्हि अस्मिन् अधिकरणे विषयः कः भवेत्? यत्र शिष्टाचारस्य स्मृतिविरोधः वा श्रुतिविरोधः वा दृश्यते तत्र अप्रामाण्यम् इति निश्चयः अत्र क्रियते। अस्मिन्नेव अधिकरणे वार्तिककारमतेन वर्णकान्तरम् आरचयति। अस्य अधिकरणस्य संज्ञा एवं कृता वर्तते। वार्तिककारमतेन स्मृत्याचार विरोधे बलाबलाधिकरणम् इत्येव संज्ञा, अधिकरणस्य संज्ञा। तेनैव स्पष्टं ज्ञायते अधिकरणे विषयः कः अस्ति इति। श्लोकं पठामि। यो मातुल विवाहादो शिष्टाचारः समानव इतराचारवन्मात्वम् अमात्वं स्मार्तबाधनात् स्मृतिमूलो हि सर्वत्र शिष्टाचारस्ततोऽत्र च अनुमेया स्मृत्या बाध्या प्रत्यक्षया तु सा। केषुचित् दक्षिणदेशेषु मातुलस्य दुहितरं शिष्टाः परिणयन्ति। अस्माभिः इदं दृश्यते एव, मातुलकन्यायाः परिणयः विवाहः क्रियते। सोऽयम् आचारः प्रमाणम् इति कः कथयति? पूर्वपक्षी कथयति। कुतः? शिष्टाचारत्वात्, शिष्टैः एव क्रियमाणत्वात्। अतः प्रमाणमेव इति कः कथयति? पूर्वपक्षी कथयति। किमिव? होलाकाद्याचारवत्। चतुर्थे अधिकरणे निरूपितमस्ति होलाकादिः शिष्टैः अनुस्रियते इति कृत्वा श्रुतिमूलकत्वम् अस्ति, कथञ्चित् स्मृतिमूलकत्वं वा श्रुतिमूलकत्वं वा अस्ति इति प्रतिपादितम्। तद्वत् अत्रापि अस्तु इति पूर्वपक्षी कथयति। केषुचित् दक्षिणदेशेषु मातुलस्य दुहितरं शिष्टाः परिणयन्ति, सोऽयम् आचारः प्रमाणं शिष्टाचारत्वात् होलाकादि आचारवत् इति चेत् एतावत्पर्यन्तं पूर्वपक्षः। न इति सिद्धान्तः आरभ्यते। कुतः इदं न प्रमाणम् इति चेत् स्मृतिविरुद्धत्वेन कालात्ययापदिष्टत्वात् अयमेव शब्दः पूर्वमपि प्रदर्शितः। यत्र श्रुतिस्मृत्योः विरोधः भवति तत्र स्मृत्या मूलभूतश्रुतेः अनुमानं न भवति, प्रत्यक्षश्रुतिबाधितत्वात् इति प्रदर्शितम्। तत्र कालात्ययापदिष्टत्वात् इति अयमेव शब्दः उपयुक्तः। तस्य अर्थः अपि अस्माभिः उक्तः, बाधितः इत्यर्थः। तदेव अत्रापि उच्यते। पश्यन्तु, शिष्टाचारस्य मूलं किं भवति इत्युक्ते स्मृतिः भवति। स्मृतिः एव विरुद्धा वर्तते मातुलकन्यायाः परिणयविषये। कथं सा स्मृतिः अत्र प्रदर्श्यते? मातुलस्य सुतामूढ्वा मातृगोत्रां तथैव च समानप्रवरां चैव त्यक्त्वा चान्द्रायणं चरेत्। चान्द्रायणव्रतमिति वर्तते, प्रायश्चित्तं कर्म, तत्कर्म कर्तव्यमस्ति। कदा? मातुलस्य सुतामूढ्वा, एवमेव मातृगोत्राम् ऊढ्वा, समानप्रवराञ्च ऊढ्वा, विवाहं कृत्वा इत्यर्थः। त्यक्त्वा अनन्तरं चान्द्रायणव्रतं कुर्यात् इति
तत्र प्रायश्चित्तम् उक्तम्। तर्हि एतादृशशिष्टाचारस्य अर्थात् मातुलकन्या परिणयरूपशिष्टाचारस्य मूलभूता स्मृतिः कथम् अवगन्तव्या अनुमानेन किल वक्तव्यम्। परन्तु प्रत्यक्ष विरुद्धा काचन स्मृतिः लभ्यते चेत् आचारेण मूलभूत स्मृतेः अनुमानमेव न संभवति बाधितत्वात् तदेव वदति। न च इति एतावत्पर्यन्तं सिद्धान्तः उक्तः। अनन्तरं कश्चन विचारः। न च स्मृत्याचारयोः मूलवेदानुमापकत्व साम्यात् समबलत्वम् इति शङ्कनीयम्। कदाचित् एवमपि प्रश्नः स्यात्, मूलभूत स्मृतेः अनुमानं न भवति इत्युक्तम्। एतत् सर्वं कदा शिष्टाचारेण स्मृतिः अनुमीयते चेत्, शिष्टाचारेण साक्षात् श्रुतिः एव मूलत्वेन अनुमीयते चेत् तदानीं समबलत्वं किल भवति इति प्रश्नः। प्रश्नः सम्यक् अवगतः वा? अवगतः। पुनः वदामि। शिष्टाचारः वर्तते किल, शिष्टाचारस्य मूलं किम् इति कथ्यते, स्मृतिः इति कथ्यते। अत एव कः क्लेशः आपन्नः इत्युक्ते प्रत्यक्षा स्मृतिः मातुलादिकन्या परिणये दोषं वदति। अतः शिष्टाचारं दृष्ट्वा अस्माभिः मूलभूत स्मृतेः अनुमानं कर्तुं न शक्यते इति उच्यते। कुतः? प्रत्यक्ष स्मृत्या तस्य बाधा। अवगतं वा इदम्? अवगतम्। अवगतं वा? अत्रैव किं पृच्छति, நான் இந்த ஒரு அம்சத்தை அப்படியே சொல்றேன் பாருங்க. சிஷ்டாச்சாரத்தை வச்சுட்டு நாம ஸ்மிருதியை கல்பிக்கணும். இப்போ இதே மாதிரி விசாரத்தை நம்ம எங்க பார்த்தோம்னு சொன்னா, ஸ்ருதி ஸ்மிருதி இந்த ரெண்டுத்துக்கும் விரோதம் வருகையில இந்த ஸ்மிருதியானது அப்பிரமாணம் அப்படின்னு சொன்னோம். ஏன் சொன்னோம் அப்படின்னு கேட்டா, இந்த ஸ்மிருதியை வச்சுண்டு நாம ஸ்ருதியை கல்பிப்போம் இல்லையா. எந்த இடத்துல பார்த்தோம்னு கேட்டா, ஔதும்பரி சர்வா வேஷ்டைத்தவ்யா அப்படின்னு ஸ்மிருதி, ஔதும்பரியும் ஸ்பிருஷ்டுவா உத்காயேத் அப்படிங்கிறது ஸ்ருதி. இந்த ரெண்டுத்துக்கும் விரோதம் வரும் பொழுது ஸ்மிருதியானது பாதிக்கப்படுறது. அதாவது இந்த ஸ்மிருதியை வச்சுண்டு இந்த சர்வவேஷ்டன ஸ்மிருதிக்கு மூலமாக இருக்கக்கூடிய ஒரு ஸ்ருதியை கல்பிக்க முடியாது அப்படின்னு சொன்னோம். ஏன் முடியாது? பிரத்யக்ஷ ஸ்ருதி விரோதமா இருக்கு. சர்வவேஷ்டனத்துக்கு விரோதமாக இருக்கக்கூடிய ஸ்ருதியே ஒண்ணு பிரத்யக்ஷமா இருக்கு. அப்போ பிரத்யக்ஷ ஸ்ருத்தியா பாதிதா பவதி இல்லையா. இது நம்ம அங்க படிச்சோம் இல்லையா. அதே மாதிரி ஒரு நிலைமை தான் இங்கேயும். சிஷ்டாச்சாரத்தை வச்சுண்டு ஸ்மிருதியை கல்பிக்கணும். என்ன மாதிரியான சிஷ்டாச்சாரத்தை வச்சுண்டு, மாதுல கன்யா பரிணயம் பண்ணிட்டு இருக்கா சிஷ்டா, அதை வச்சுண்டு மூலபூத்தமா ஒரு ஸ்மிருதியை கல்பிக்கணும். என்ன ஸ்மிருதியை கல்பிக்கணும்? மாதுல கன்யா சக பரிணயா கர்த்தும் சக்கியா அல்லது கர்த்தவியா அப்படின்னு ஏதோ ஒண்ணு கல்பிக்கணும். ஸ்மிருதி வாக்கியத்தை கல்பிக்கணும். எதை வச்சுண்டு? சிஷ்டாச்சாரத்தை வச்சுண்டு. ஆனா கல்பிக்கிற சமயத்துல இங்க பாருங்க, இங்க பிரத்யட்சமாகவே விருத்தமான ஒரு ஸ்மிருதி இருக்கு. என்னது? மாதுல கன்யாம் மாதுலஸ்ய சுதா மூட்வா இப்படிலாம் ஒரு ஸ்மிருதி இருக்கு. அப்போ சிஷ்டாச்சாரத்தை வச்சுட்டு நம்மளால என்ன கல்பிக்க முடியாது? மாதுல கன்யா பரிணயத்தை இருக்கக்கூடிய ஸ்மிருதியை கல்பிக்க முடியாது மூலபூதமா. சரிதானே? சரி. இப்ப எல்லாருக்கும் இது ஸ்பஷ்டமா புரிஞ்சிருக்கு இல்லையா? இங்க என்ன கேள்வி கேட்கிறா, இந்த மாதிரியான மூலபூதமான ஸ்மிருதி கல்பிக்க முடியாதுன்னு சொல்றேன், இது எங்க எப்போ அப்படின்னு கேட்டா, சிஷ்டாச்சாரத்தினுடைய மூலம் ஒரு ஸ்மிருதியை கல்பிக்கிறதாக இருந்தால், நான் என்ன சொல்றேன், சிஷ்டாச்சாரத்தை வச்சுட்டு நேரடியாக நான் ஸ்ருதியை கல்பிக்கிறேன். இப்ப பாருங்க, சிஷ்டாச்சாரம் அது ஸ்மிருதியை கல்பிக்கணும் அப்படின்னு சொன்னா இங்க விரோதமான ஒரு ஸ்மிருதி இருக்கு, பாதிக்கும். இப்போ நான் என்ன பண்றேன், பைபாஸ் அப்படின்னு சொல்றேன் இல்லையா, தாண்டி போறது.
நான் ஸ்மிருதியை கல்பிக்கல. இந்த சிஷ்டாச்சாரத்துக்கு மூலம் ஒரு ஸ்ருதின்னு நான் சொல்லி வர்றேன். அப்ப இந்த இப்போ பலமா இருக்காது. அந்த ஸ்மிருதியை காட்டிலும் இது பலம்னு ஆயிடும் இல்லையா? இப்ப நிலைமை எப்படின்னு புரியுறதா? கேள்வி கேட்கறோடைய அபிப்பிராயம் என்னன்னு புரியுறதா? புரியுது. எல்லாருக்கும் புரிஞ்சிருக்கு இல்லையா? இது இந்த கேள்வி எல்லாருக்கும் புரிஞ்சிருக்கு இல்லையா? இதத்தான் கேட்கிறேன் பாருங்க. சொல்லுங்க. கடைசி விஷயம் மட்டும் திருப்பி சொல்லுங்களே. சிஷ்டாச்சாரத்தை வச்சுட்டு அந்த சிஷ்டாச்சாரத்துக்கு ஒரு ஸ்மிருதி மூலம்னு சொன்னாதானே இந்த விருத்தமான ஒரு ஸ்மிருதி இருக்கு, கல்பிக்கக்கூடிய ஒரு ஸ்மிருதிக்கு ரெண்டும் வரும். ரெண்டுக்கும் விரோதம் இருக்கவே இந்த கல்பிக்கக்கூடிய ஸ்மிருதி பாதிக்கும். ஆமாண்ணா, இப்ப அதை தாண்டி இப்ப ஸ்ருதியை கல்பிக்க முடியுமா? அதாவது நான் சிஷ்டாச்சாரத்துக்கு மூலம் நான் ஸ்மிருதின்னே சொல்ல மாட்டேன். இந்த சிஷ்டாச்சாரத்துக்கு ஒரு ஸ்ருதி தான் மூலம்னு நான் சொல்றேன். எப்படி ஸ்மிருதிக்கு மூலம் ஸ்ருதி தானே, அத போல சிஷ்டாச்சாரத்துக்கு நேரடியாக ஸ்ருதி மூலமா இருக்கட்டுமே. ஏன் சிஷ்டாச்சாரத்துக்கு மூலம் ஒரு ஸ்மிருதி, அதுக்கப்புறம் ஸ்ருதி, இப்படி இந்த கிரமத்துல போகணும்? நேரடியா அப்படி இருக்க கேள்வி கேட்கிறா. இதுல ஒரு விசாரம். இப்ப நமக்கு ஏற்கனவே சித்தாந்தம் நமக்கு தெரிஞ்சிருக்கு. நம்ம இந்த அதிகரணங்கள் எல்லாம் படிக்காமலேயே இந்த பிரயோகங்களையோ இந்த ஸ்லோகங்களையோ பார்த்ததுனால நம்ம என்ன சொல்றோம், நமக்கு ஏற்கனவே புத்தியில உபஸ்திதமா இருக்கு. சிஷ்டாச்சாரத்தை வச்சுட்டு அடுத்த ஸ்டெப்ல இருக்கக்கூடிய ஸ்மிருதி தான் கல்பிக்க முடியும், நேரடியாக ஸ்ருதி கல்பிக்க முடியாது, நமக்கு ஏற்கனவே தெரிஞ்சிருக்கு இல்லையா? அது தெரியாதவன் ஒருத்தர் இந்த அதிகரணம் படிக்கிறான்னு வச்சுப்போம், அவனுக்கு இந்த கேள்வி வரும் தானே. அந்த கேள்விதான் கேட்கிறான். நச்ச ஸ்மிருத்யாச்சாரயோஹோ மூல வேத அனுமாபகத்துவ சாமியாத் சமபலத்துவம் இதி நச்ச சங்கனீயம். சாட்சாத் சிஷ்டாச்சாரேண ஸ்ருதேஹ கல்பனமஸ்து इति न प्रष्टव्यम्. प्रश्नः अधुना सम्यक् अवगतः किल? अवगतः. होलाकादि सदाचारस्य अन्वादि स्मृतिवत् वेद अनुमापकत्व अयोगात्. पश्यन्तु, स्मृत्या श्रुतिः अनुमीयते इति अस्माभिः पठितं, तत् समीचीनं. कुतः स्मृतिकर्तारः मन्वादि ऋषयः तेषां तु तथा सामर्थ्यमस्ति, अन्यत्र अस्माकं प्रत्यक्ष रूपेण अविद्यमानमपि श्रुतिवाक्यं दृष्ट्वा उल्लेखनं कर्तुं सामर्थ्यमस्ति. केषां ऋषीणां. शिष्टाचारः इति तु कैः अनुष्ठीयते? केषां शिष्टाचारः? सामान्य मनुष्याणाम् अस्मदादीनाम् एव आचारः. अस्मदादीनां तु तादृशं सामर्थ्यं नास्ति. साक्षात् अन्यत्र अन्यस्य अपरिचित वेदवाक्यं किञ्चित् बुद्ध्वा तस्य अर्थः शिष्टाचाररूपेण क्रियते इति, आचाररूपेण अनुश्रीयते इति वक्तुं न शक्यते. ऋषीणां यादृशं सामर्थ्यमस्ति तादृशं सामर्थ्यम् अधुनातन विद्यमानानां शिष्टानां न वर्तते इत्यभिप्रायः. यदि सामर्थ्यं स्यात्, ऋषीणां यादृशं सामर्थ्यं वर्तते तादृशमेव सामर्थ्यं एतेषामपि स्यात्, तर्हि साक्षात् श्रुति मूलकत्वं कल्पयितुं शक्येत. परन्तु तथा नास्ति. अयं विषयः सम्यक् विहितः वा? विहितः. तदेव वदति, होलाकादि सदाचारस्य मन्वादि स्मृतिवत् वेद अनुमापकत्व अयोगात्. कुतः अयोगः? न हि इदानीन्तनाः शिष्टाः मन्वादिवत्, मन्वादि ऋषिवत्, याज्ञवल्क्यादि ऋषिवत् देश काल विप्रकृष्टं वेदं दिव्यज्ञानेन साक्षात्कर्तुं शक्नुवन्ति. न हि शक्नुवन्ति इति अन्वयः. के न शक्नुवन्ति? इदानीन्तनाः शिष्टाः न शक्नुवन्ति, ते तु शक्नुवन्ति, याज्ञवल्क्यादयः मन्वादयः. स्पष्टम् अवगतं वा? अधुना वाक्यस्य अर्थः सम्यक् गृहीतः वा? सम्यक् गृहीतम्.
तदेव वदन्ति न हि इदानीन्तनाः शिष्टाः मन्वादिवत् देशकाल विप्रकृष्टं वेदं दिव्यज्ञानेन साक्षात्कर्तुं शक्नुवन्ति न हि शक्नुवन्ति इति अन्वयः सम्यक् योजनीयः। येन शिष्टाचारः मूलवेदम् अनुमापयेत् येन इत्युक्ते येन सामर्थ्येन यदि सामर्थ्यं स्यात् एतेषामपि शिष्टानां साक्षात् वेददर्शनं दिव्यज्ञानेन कर्तुं शक्येत तदानीम् एतेषाम् आचारस्य मूलं श्रुतिः एव इति वक्तुं शक्येत तथा नास्ति। शक्नोति च यः कोऽपि शिष्टः यत्र क्वापि तर्हि अधुना विद्यमानानाम् इदानीन्तनानां कीदृशं सामर्थ्यमस्ति इत्युक्ते एतादृशं सामर्थ्यं वर्तते तत्र तत्र देशान्तरे अनुष्ठानं दृष्ट्वा तत् कर्तुं तादृशयोग्यता तु वर्तते। अन्यं देशं गच्छन्ति तत्र कस्मिंश्चित् कर्मणि समन्वयं प्राप्य तत्र दृष्ट्वा एवमपि कर्तुं शक्यते इति जानन्ति तादृशसामर्थ्यं वर्तते। तदेव वदति शक्नोति च यः कोऽपि शिष्टः यत्र क्वापि देशविशेषे कालविशेषे च यं कञ्चन अपि होलाकादि आचारस्य मूलभूतं स्मृतिग्रन्थम् अवलोकयितुं शक्नुवन्ति। एवं रूपेण अनुष्ठानं वा स्मृतिग्रन्थं वा द्रष्टुं शक्नुवन्ति। वयमपि तथैव कुर्मः। अधुना क्वचित् धर्मविषये संशयः चेत् अनुष्ठानविषये संशयः चेत् निर्णयसिन्धुः इति स्वीकृत्य पश्यामः। अनन्तरं स्मृतिग्रन्थम् इति कञ्चित् ग्रन्थम् आदाय स्मृतिग्रन्थम् आदाय तत्र कथं निर्णयः अस्ति इति वयम् अधुनापि पश्यामः। तादृशसामर्थ्यम् अस्माकं वर्तते। परन्तु अन्यत्र श्रुतौ यत्र क्वचित् विद्यमानं द्रष्टुं तु सामर्थ्यं नास्ति। तदेव वदति शक्नोति च यः कोऽपि शिष्टः यत्र क्वापि देशविशेषे कालविशेषे च यं कञ्चनापि होलाकादि आचारस्य मूलभूतं स्मृतिग्रन्थम् अवलोकयितुं शक्नोति इत्यत्र अन्वयः। तस्मात् शिष्टाचारेण स्मृतिरेव अनुमातुं शक्यते न तु श्रुतिः। साक्षात् श्रुतेः अनुमानं न सम्भवति। अधुना तु विरोधः पुनः सम्पादितः। यदि स्मृतिरेव शिष्टाचारेण अनुमीय तर्हि प्रत्यक्षस्मृत्या अनुमितस्मृतेः बाधः भवति। विरोधः पुनः वर्तते इति निरूपितम्। अनुमिता च स्मृतिः विरुद्धया प्रत्यक्षया स्मृत्या बाध्यते। अतएव आहुः किम् आहुः आचारत्तु इति वर्तते। आचारात्तु इति भवेत्। आचारात् तु स्मृतिं ज्ञात्वा आचारात् स्मृतिरेव ज्ञायते इत्यर्थः। तु इति शब्देन श्रुति कल्पनं वार्यते। आचारात् तु स्मृतिं ज्ञात्वा श्रुतिः विज्ञायते ततः स्मृतिं प्रकल्प्य ततः श्रुतिः कल्प्यते इत्यस्तु क्लेशो नास्ति। तेन अतएव स्मृत्यपेक्षया शिष्टाचारस्य दौर्बल्यं कथं द्व्यन्तरितं तस्य प्रामाण्यं स्मृत्यपेक्षया शिष्टाचारस्य द्व्यन्तरितं द्विगुणितं तत्र अवकाशः वर्तते व्यवधानं वर्तते इति कृत्वा अस्माकं भाषया वक्तव्यम् इत्युक्ते एकं सोपानम् अधिकं वर्तते। श्रुत्यपेक्षया स्मृतेः प्रामाण्यं नास्ति इति उक्तं। तदपेक्षया पश्यामश्चेत् एकं सोपानम् अधिकमस्ति इत्युक्ते किञ्चित् किम् अधः वर्तते शिष्टाचारः इति सामान्यभाषया उच्यते। तदेव अत्र उक्तं तेन द्व्यन्तरितं। तेन इत्युक्ते यस्मात् शिष्टाचारेण स्मृतिं प्रकल्प्य ततः एव श्रुतिः कल्प्यते तेन तस्मात् कारणात् द्व्यन्तरितं तस्य शिष्टाचारस्य प्रामाण्यं विप्रकृष्यते बहुदूरे भवति इत्यर्थः। तस्मात् ईदृशस्य आचारस्य अप्रामाण्यम् अभ्युपेयम् अवगन्तव्यम्। ईदृशस्य इत्यस्य अभिप्रायः कः? स्मृतिविरुद्धस्य शिष्टाचारस्य अप्रामाण्यम् अवगन्तव्यम्। अत्रैव पुनः अन्यत् अधिकरणं रचितं। तत्रैव अपरं वर्णकम् आरचयति। किं तत्?
लौकि अत्र श्लोकस्य विवरणं क्रियते। यो मातुलविवाहादौ शिष्टाचारः समानवा यः शिष्टाचारः कीदृशः मातुलविवाहादिविषये विवाहादौ इत्युक्ते विवाहादिविषये इत्यर्थः विषयसप्तमी मातुलविवाहादौ यः शिष्टाचारः सः मा नव प्रमाणं नव इतराचारवत् मात्वं तोलाकादि आचारवत् मात्वं प्रमाणत्वं वर्तते एव अमात्वं स्मार्तबाधनात् इति सिद्धान्तः उच्यते। इतराचारवत् मात्वम् इतिवत् इति पर्यन्तं पूर्वपक्षः। तदनन्तरम् अमात्वम् एतादृश शिष्टाचारस्य अप्रामाण्यं कुतः स्मार्तबाधनात् साक्षात् स्मृतिबाधः अत्र वर्तते इति कृत्वा स्मृतिमूलो हि सर्वत्र शिष्टाचारः न तु साक्षात् श्रुतिमूलः। ततः तस्मात् कारणात् अत्र च अनुमेया स्मृतिः स्मृत्या बाध्या प्रत्यक्ष स्मृत्या बाध्या प्रत्यक्षया स्मृत्या बाध्या सा इत्युक्ते अनुमेया स्मृतिः इति समन्वयः। अनन्तरं वर्णकान्तरम् उच्यते। तत्रैव अपरं वर्णकम् आरचयति लौकिको वाक्यगोवार्थः त्रिवृदादेः समत्वतः उभौ विध्यर्थवादैकवाक्यत्वात् अस्त्विहान्तिमः। पश्यन्तु त्रिवृत् बहिष्पवमानम् इति श्रुतौ त्रिवृत् बहिष्पवमानम् इति श्रुतिः तस्मिन् तस्यां श्रुतौ त्रिवृत् शब्दस्य त्रैगुण्यं लोकसिद्धः अर्थः। लोके अस्माभिः कथम् उच्यते कुत्र व्यवहारः क्रियते कुत्र शब्दप्रयोगः क्रियते इत्युक्ते त्रिवृत् इति शब्दः त्रैगुण्यबोधकः लोके प्रसिद्धः वर्तते। परन्तु अत्र त्रिवृत् शब्दस्य कः अर्थः इति प्रश्नः। वाक्यशेषात् ऋत्त्रयात्मकेषु त्रिषु सूक्तेषु अवस्थितानां बहिष्पवमानात्मक स्तोत्र निष्पादन क्षमानाम् उपास्मी गायतानरः इत्यादीनां ऋचां नवकमर्थः। पश्यन्तु त्रिवृत् शब्दस्य त्रैगुण्यम् अर्थः लोके वर्तते वेदे तु तथा नास्ति। नवकमर्थः तत् कथं ज्ञायते इत्युक्ते बहिष्पवमानस्तोत्रम् इति एकं स्तोत्रं तत्र निष्पादनक्षमाणां ऋचां कः अर्थः निष्पादन शब्दस्य साधनम् इत्यर्थः। कस्य साधनं बहिष्पवमानस्तोत्र साधनं। साधनं किं तत् इत्युक्ते ऋचः। तर्हि बहिष्पवमानस्तोत्र साधनीभूतानां ऋचां संख्या अत्र उच्यते। ताः ऋचः कति वर्तन्ते नव वर्तन्ते। तर्हि त्रिवृत् शब्दस्य कः अर्थः भवेत् नवकमर्थः इति अवगम्यते। तत् कथं वाक्यशेषाद् अवगम्यते। पश्यन्तु अत्र अस्माभिः इदमपि ज्ञातव्यम् अर्थवादस्य विधायकत्वेन अप्रामाण्यं निरूपितं केवलं स्थावकत्वेनैव प्रामाण्यम् इति तेन ह्यन्यं क्रियते इत्यादिषु उक्तं स्मर्यते वा स्थावकत्वेनैव प्रामाण्यमिति। अत्र तु अर्थनिर्णायकत्वेन अपि प्रामाण्यम् अर्थवादानाम् उच्यते। तदपि बुद्धौ स्थापनीयमस्ति। अर्थवादस्य विधायकत्वेन यद्यपि प्रामाण्यं नास्ति केवलं स्थावकत्वेनैव इति तत्र उक्तं यद्यपि अथापि एवमपि प्रामाण्यं वर्तते इति निरूप्यते। एवमपि इत्यस्य अभिप्रायः कः क्वचित् अर्थनिर्णायकत्वेन तत् प्रदर्श्यते। अत्र नवभिस्तुवते इति वर्तते अर्थवादः। तदादाय एव अत्र त्रिवृत् शब्दस्य नवकमर्थः इति निर्णीयते। अग्रे तत् सिद्धान्ते उच्यते। अधुना अस्य वाक्यस्य अर्थः गृहीतः वा इति पश्यन्तु। वाक्यशेषात् यद्यपि लोके त्रिवृत् शब्दस्य त्रित्वम् अर्थः अथापि वाक्यशेषात् अर्थवाद वाक्यवशात् ऋत्त्रयात्मकेषु त्रिषु
सूक्तेषु अवस्थितानां ऋचां संख्या इत्यन्वयः ऋत्रयात्मकेषु त्रिषु सूक्तेषु अवस्थितानां निष्पादनक्षमाणाम् अर्थात् स्तोत्र साधनीभूतानां तदपि कस्य स्तोत्रस्य बहिष्पवमानात्मक स्तोत्र साधनभूतानां साधन समर्थानां निष्पादन क्षमानाम् उपास्मै गायता नरः इत्यादीनां ऋचां नवकमर्थः। वाक्यस्य अर्थः सम्यक् गृहीतः वा? तत्र धर्म निर्णये वेदस्य प्रबलत्वे अपि पद पदार्थ इतोपि पूर्वपक्षः प्रवर्तते। अधुना स्थितिः उक्ता। पूर्वपक्षः अधुना वदति किं वदति? एतादृश वाक्यशेषः अस्ति तत्सर्वं समानं, परन्तु शब्द तदर्थ निर्णये वेदः वा भवतु लौकिकः वा भवतु व्यवहारः एव तत्र प्रमाणं। लोके तु व्यवहारः कुत्र वर्तते? त्रित्वबोधने एव अयं शब्दः उपयुज्यते, तर्हि तथैव त्रित्वमेव अर्थः इत्येव अस्तु इति कथयति। तत्र धर्म निर्णये वेदस्य प्रबलत्वे अपि पद पदार्थ निर्णये लोकवेदयोः समान बलत्वात् वाक्यार्थः स्पष्टं गृहीतः किल? अधुना विवरणम् अपेक्षितं वा? अत्र पश्यन्तु, धर्म निर्णय विषये वेदवाक्यं अत्यन्तं प्रबलं भवतु। वेदार्थ इति न, केवल शब्द तदर्थ निर्णये तु वेदस्यैव प्राबल्यं वर्तते इत्यत्र किमपि निगमकं नास्ति। तस्मात् समान बलत्वात् उभावपि अर्थौ विकल्पेन ग्रहीतव्यौ इति चेत् एतावत्पर्यन्तं पूर्वपक्षः। सिद्धान्तः उच्यते लौकिक अर्थ स्वीकार पक्षे विधिवाक्ये अर्थः त्रैगुण्यं भवति। लौकिक व्यवहारापेक्षया वैदिक व्यवहारः प्रबलः न वा इत्यत्र अयं विचारः मास्तु, समबलत्वमेव अस्तु। अथापि लौकिक व्यवहारानुसारेण त्रित्व स्वीकारे अर्थवाद विधिवाक्ययोः या एकवाक्यता तस्य भङ्गः स्यात्। कथम् इति चेत् लौकिक व्यवहारानुसारेण त्रिवृत् बहिष्पवमानम् इत्यत्र त्रिवृत् शब्दस्य त्रैगुण्यम् अर्थः इति स्वीक्रियते चेत् तर्हि पश्यन्तु, अग्रे नवभिस्तुवते इत्यत्र नवशब्दः श्रूयते अर्थवादवाक्ये। नवभिः स्तवः क्रियते इति। तर्हि उभाभ्यामपि अर्थवाद विधिवाक्याभ्यां समान अर्थ प्रतिपादनं कृतं वा विरुद्धार्थ प्रतिपादनं कृतं वा इत्युक्ते सामानाधिकरण्यम् अस्ति न वा? सामानाधिकरण्यम् अस्ति वा? कथं पश्यन्तु, विधिवाक्ये तु लौकिक व्यवहारानुसारेण त्रिवृत् शब्दस्य त्रैगुण्यम् अर्थः गृहीतः, अर्थवादे तु स्पष्टं नवभिस्तुवते इति वर्तते। तर्हि समानार्थबोधकत्वम् अस्ति वा उभयोः? अस्ति वा? नास्ति भोः? नास्ति नास्ति सरि, नास्ति इति उच्यते। सम्यक्, नास्ति इति उक्तं चेत् सम्यक्। तर्हि उभयोः एकवाक्यता भङ्गः भवति किल? तदर्थम् अस्माभिः किं कर्तव्यमस्ति? त्रिवृत् शब्दस्य अर्थवाद वशात् वाक्यशेषवशात् नवत्वम् अर्थः एवम् अर्थवर्णनं क्रियते चेत् एकवाक्यता तथैव रक्षितः भवति। अधुना अवगतः वा अर्थः? तदेव अत्र उच्यते। पश्यन्तु, लौकिकार्थ स्वीकार पक्षे विधिवाक्ये अर्थः कः भवति? त्रैगुण्यम् अर्थः भवति। तदानीम् अर्थवादवाक्ये स्तोत्रीयाणां ऋचां नवकम् इत्येवम् उक्तम्। अतः विध्यर्थवादयोः वैयधिकरण्यात् नाम विभिन्नार्थ प्रतिपादकत्वेन एकवाक्यत्वं न स्यात्। अतः एकवाक्यत्वाय स्तोत्रीयाणां नवकमित्येव विधिवाक्ये नियतः अर्थः ग्राह्यः, नियमेन अर्थः ग्राह्यः। तर्हि लोके त्रैगुण्यमर्थः वर्तते इति चेत् किञ्च प्रयोगे अपि
श्रौतप्रयोगे अपि त्रिवृत् शब्देन क्वचित् त्रैगुण्यम् अर्थः अपि उच्यते। सर्वत्र नवकम् इत्येव अर्थः इति न। भवन्तः दृष्टवन्तः स्युः कदाचित्। श्रौतप्रयोगे अपि त्रिवृत् शब्देन त्रैगुण्यमेव क्वचित् उच्यते, तद् लौकिकव्यवहारमादाय अथवा लक्षणया इत्यर्थः स्वीकर्तव्यः। अयं समग्रोऽपि विषयः श्लोके उक्तः वर्तते। लौकिको वाक्यगो वा इति वर्तते। लौकिकः इत्युक्ते लौकिकव्यवहारः, वाक्यगः इत्युक्ते वेदवाक्यगतः अर्थः, अर्थवादवाक्यगत नवत्वमर्थः। वाक्यगोवार्थः त्रिवृदादेः, त्रिवृदादिशब्दानाम् आदिशब्देन शेनादिशब्दः अपि ग्राह्यः। शेनशब्दस्य अर्थः कः? त्रिवृदादेः समत्वतः प्रयोगे उभयोः लौकिकवैदिकयोः समबलत्वं वर्तते। अतः उभौ ग्राह्यौ इति पूर्वपक्षः। विध्यर्थवादैकवाक्यत्वात् अस्तु इह अन्तिमः। अन्तिमः इत्युक्ते वाक्यगः अर्थः, अर्थवादवाक्योक्तः यः नवकमर्थः स एव अर्थः अत्र भवेत्। कुतः? विध्यर्थवादैकवाक्यतायाः परिरक्षणाय इति समग्रः अपि अधिकरणविषयः सङ्गृहीतः वर्तते। अत्र समापयामः। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः।